ॐ श्रीकृष्ण शरणं मम गोपिका जीवनस्मरणं गोविन्दा गोविन्दा सद्गुरुनाथ महाराज की जय। शुक्लां भरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। नमो नमः सद्गुरुभ्यो नमो नमः। नमो नमः सद्गुरुभ्यो नमो नमः। सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रय विनाशाय श्रीकृष्णाय वयं नुमः। यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरह कातर आजुहाव पुत्रेति तन्मयतया तरवोऽभिनेदुः तं सर्वभूतहृदयं मुनिमानतोऽस्मि। यस्वानुभावमखिलश्रुतिसारमेकम् अध्यात्मदीपम् अतिथितीर्षतां तमोन्धं संसारिणां करुणयाः पुराणगुह्यं तं व्याससूनुमुपयामि गुरुं मुनीनां। योगीन्द्राय नमस्तस्मै शुकाय ब्रह्मरूपिणे संसार सर्पदष्टं यो विष्णुरातममुमुचते कालव्यालमुखग्रास त्रासनिर्नाशहेतवे श्रीमद्भागवतं शास्त्रं कलौकीरेण भाषितम् एतस्मादपरं किञ्चित् मनःशुद्ध्येन विद्यते जन्मान्तरे भवेत् पुण्यं तदा भागवतं लभेत् ज्ञानवैराग्यसम्पूर्णान् हरिभक्तिपरायणान् पूर्वाचार्यात् अहं वन्दे सम्प्रदायप्रवर्तकान् भगवन्नाम साम्राज्य लक्ष्मी सर्वस्वविग्रहम् श्रीमद्बोधेन्द्रयोगीन्द्र देशिकेन्द्रम् उपास्महे। कलिकालोचितं धर्मं नाम संकीर्तनात्मकं निर्णेतुम् अवतीर्णं तं प्रेमिकं सद्गुरुं भजे। हरे रामेति कृष्णेति नाम संकीर्तनं सदा लोकक्षेमाय कुर्वन्तं प्रेमिकं सद्गुरुं भजे। जन्माद्यस्य यतोऽन्वयात् इतरतश्चार्तेष्वभिज्ञस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः तेजो वारिमृदां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि धर्मः प्रोज्झितकैतवोऽत्र परमो निर्मत्सराणां सतां वेद्यं वास्तवमत्र वस्तु शिवदं तापत्रयोन्मूलनं श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यतेऽत्र कृतिभिः शुश्रूषिभिस्तत्क्षणात् निगमकल्पतरोर्गलितं फलं शुकमुखात् अमृतद्रवसंयुतं पिबत भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। श्रीमद्भागवताख्योऽयं प्रत्यक्षः कृष्ण एव हि स्वीकृतोऽसि मया नाथ मुक्त्यर्थं भवसागरे मनोरथो मदीयोऽयं सफलः सर्वथा त्वया निर्विघ्नेनैव कर्तव्यो दासोऽहं तव केशव। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्दा गोविन्दा सद्गुरुनाथ महाराज की जय। Welcome everyone. Okay, so we'll do a review of 25 today. I think the 44 stanzas, we can do 22 each. Vani Garu, can you do 22, and Shobha, you can do remaining half. Book tottite, but I'm going to try. Thank you, Rajesh. No problem. Narayadiyam practice lo kandirken. Thank you. Rajesh sir, can I do it next time? I didn't get to practice. Okay. Same here, but I'll try. Saira. Okay. You can, who was Narayani? Can you do? No. Okay. Who else? Jayashree Pandela. Okay. Who, me or Jayashree? Jayashree Ram. First Nana. No, you can go ahead. Yeah. Sorry, Rajesh. No worries. No worries. Try पण्डः अद पञ्चविंशोऽध्यायः शौनक उवाच कपिलस्तत्त्वसंज्ञादा भगवान् आत्ममायया जातः स्वयं च साक्षात् आत्मप्रज्ञ
आत्मप्रज्ञप्तये नृणां न हस्यस्य वश्मनः पुंसां वरिं नः सर्वयोगिनां विश्रुतौ श्रुतदेवस्य भूरि तृप्त्यन्ति मे सवः यत् यत् विदत्ते भगवान् स्वच्छन्दात्मा आत्ममायया तानि मे श्रद्धदानस्य कीर्तन्यान्यनुकीर्तय सूत उवाच द्वैपायन स कस्त्वेवं मैत्रेयो भगवांस्तदा ब्राहेदं विदुरं प्रीतः आन्वीक्षिक्ष्यां प्रचोदितः मैत्रेय उवाच पितरि प्रस्थितेरण्यं माधुः प्रियचिकीर्षया तस्मिन् बिन्दुसरेवात् सीत् भगवान् कपिलः किल तमासीनम् अगर्मानं तत्त्वमार्गाग्रदर्शनं स्वसुदं देवहूत्याः तादु संस्मरदीवचः देवहूतिरुवाच निर्विण्णा निदरां भूमन् असत् इन्द्रिय दर्शनात् येन सम्भाव्यमानेन प्रपन्नान्दं तमः प्रभो तस्य त्वं तमसोऽन्दस्य दुष्पारस्यात्यपारकं चक्षुर्जन्मनामन्ते लप्तं मे त्वदनुग्रहात् य आद्यो भगवान् पुंसाम् ईश्वरो वै भवान् किल लोकस्य तमसान्दस्य लोकस्य तमसान्दस्य चक्षुः सूर्य इवोदितः अदमे देव सम्मोहम् अभाक्रष्टुं त्वमर्हसि योगग्रहोऽहं ममेदीत्ये तस्मिन् योजितस्त्वया तं त्वा गदाहं शरणं शरण्यं स्वभृत्य संसारदोरः कुटरां तरोः कुठारम् संसारतरोः कुटारं जिज्ञासयाहं प्रकृतिः पुरुषस्य नमामि सद्धर्मविदां वरिष्ठं The second line la purushasya long purushasya okay purushasya okay idi swamadur niravathyam ipsitam nishamya pumsam abhavargavardhanam yabhinantyatma vadam sadam kadihi pabasha isha स्मित शोभितनानः ताननः श्री भगवानुवाच योग आत्यात्मिकः पुंसां मदो निश्रेयसाय मे अत्यन्तो परदिर्यत्र दुःखस्य च सुखस्य च तमीमं ते प्रवक्ष्यामि यमवोचं पुराणगे ऋषीणां श्रोतकामानां योगं सर्वांग नैपुणं चेदः कल्वस्य पन्दाय मुक्तये सात्मनो मदं गुणेषु शक्तं बन्धाय रदं वा पुंसि मुक्तये अहं ममाभिमानोक्तैः कामलोपादिभिर्मलैः वीदं यदा मनः शुद्धम् अदुःखम् असुखं समं तदा पुरुष आत्मानं केवलं प्रकृतिः परं निरन्तरं स्वयं ज्योतिः अनिमानम् अखण्डितं ज्ञानवैराग्ययुक्तेन भक्तियुक्तेन सात्मना परिपश्यत् युदासीनं
प्रकृतिं च हदौसजम् न अतौजसं हदौजसम् न युज्यमानाय भक्त्या भगवत्यखिलात्मनि शत्रु शत्रुषोऽस्ति शिवः पन्दा योगिनां ब्रह्मसिद्धये प्रसङ्गमजरं पाशम् आत्मनः कवयो विदुः स एव साधुषु कृदो मोक्षद्वारम् अपावृतम् तितिक्षवः तिदिक्षवः कारुणिकाः सुहृदः सर्वदेहिनाम् अजातशत्रवः शान्ताः साधवः साधुभूषणाः मय्यनन्येन भावेन भक्तिं कुर्वन्ति ये दृढां मत्कृते त्यक्तकर्माणः स्वजनबान्धवाः. Stop there, yeah. मदाश्रया कदा मृष्टाः शृण्वन्ति कथयन्ति च तपन्ति विविधास्तापाः नैतान्मद्गतश्चेतसः तयेद साधवः साध्वी सर्वसङ्गविवर्जिताः सङ्गस्तेष्वदते प्रार्थ्यः सङ्गतो अशराहिते सदां प्रसङ्गान् मम वीर्य संवितो भवन्ति हृत्कर्णरसायना कथाः तज्जोक्षणाद् धनाद् आशव पवर्गवर्त्मनि भक्तिरनुग्रमिष्यति भक्त्या पुमाञ्जाद विराग ऐन्द्रियाद् दृष्टश्रुतान् मद्रचनानुचिन्तया चित्तस्य यद्दो गृहेण योगयुक्तो यदिष्यते रुजुभिर्योगमार्गैः And the second line just before the grahane and the word grahane yoga yukto. ग्रहणे योगयुक्तो यदिष्यते रुजुभिर्योगमार्गैः असेवयायं प्रकृतोर्गुणानां ज्ञानेन वैराग्य विजृम्भितेन योगेन मय्यर्पितया च भक्त्या मां प्रत्यगात्मानमिहावरुन्ते. देवहूतिरुवाच काचित्युचिता भक्तिः कीदृशी मम गोचरा यया पदं ते निर्वाणम् अज्ञसान् वाश्वनावहं योगो भगवद्बाणो निर्वाणात्मं स्वयमोदितः कीदृशः कदि शाङ्कादि यदस्तत्त्वावबोधनं तदेतन्मे विजानीहि यथाहं मन्दधीर्हरे सुखं बुद्ध्येय दुर्बोधं योषा भवदनुग्रहात्. मैत्रेय उवाच विदित्वार्थं कपिलो माधुरित्तं जातस्नेहो यत्र तन्वाभिजातः तत्त्वां न्यायं यत्प्रवदन्ति साङ्ख्यं प्रोवाच वै भक्तिविधानयोगं. श्रीभगवानुवाच देवानां गुणलिङ्गानाम् आनुश्रविककर्मणां सत्त्व एवैकमनसो वृत्तिः स्वाभाविकी द्वया under the manaso kapran comma sattva evaika manaso वृत्ति स्वाभाविकी द्वया अनिमित्ता भागवती भक्ति सिद्धेर्करीयसी जरयत्याशु याघोषं निकीर्णमनलो यदा नैकात्मतां मे स्मृयन्ति केचित् मत्पादसेवा बिरदा मदीहाः येन्योन्यदो भागवत प्रजस्य सभाजयन्ते मम पौरुषाणि पश्यन्ति ते मे रुचिराण्यं वसन्तः प्रसन्न वक्त्रारुणलोचनानि रूपाणि दिव्यानि वरप्रदानि साकं वाचं स्पृहणीयां वदन्ति
दैर्दर्शनीयावयवैरुदार विलासहासे क्षितवामसुग्धैः सुग्धैः हृदात्मनो हृद प्रणांश्च भक्तिः अनिच्छदो मे गदिम् अण्बीं प्रयुङ्क्ते And the अदो second line, just a small correction. Hrita pranamscha. Yes. Okay, pranamscha. प्राणांश भक्तिः अनिच्छदो मे गदिम् अण्बीं प्रयुङ्क्ते अदो विभूतिं मयमाय विनस्ताम् ऐश्वर्यमष्टाङ्गमनुप्रवृत्तं श्रियं भागवतीं वास्पृहन्ति भद्रां परस्य मे देष्णुवदेतु लोके न कर्हिचिन्म चिर्मत्परा शान्तरूपे नङ्क्ष्यन्ति नो मे निमिषो लेडिहेतिः येषामहं प्रिय आत्मसुदश्च सखा गुहृतो दैवमिष्टम् इमं लोकं तदेवामुम् आत्मानमुपयायिनम् आत्ममानमधु ये चेह ये रायः पश वो गृहाः विसृज्य सर्वानन्यांश्च मामेवं विश्वतो मुगं भजन्त्यनन्यया भक्त्या तान्यमृत्योरतिपारे Last word, tan mrityoratipareye. तां मृत्योरतिपारये नान्यत्र मद्भगवदः प्रादनभू ऋषेश्वरात् आत्मनः सर्वभूतानां भयं तीव्रं निवर्तते मद्भयात्वादिवातोऽयं सूर्यस्तपदि मद्भवात् वर्षदीन्द्रो Dahat yagnihi. Oh, sorry. ताग्यग्निः मृत्युश्रदि मद्भयाद् ज्ञानवैराग्ययुक्तेन भक्तियोगेन योगिनः क्षेमाय पादमूलं मे प्रविशन्त्य कुतो भयम् एतावानेव लोकेऽस्मिन् पुंसां निःश्रेयसोदयः तीव्रेण भक्तियोगेन मनोमय्यर्पितं स्थिरम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे कापिलोक्यो वाक्याने पंचविंशोऽध्यायः श्रीहरे नमः श्रीहरे नमः श्रीहरे नमः गोपिका जीवनस्मरणं गोविंद गोविंद सद्गुरुनाथ महाराज की जय. Shubhan, the last is the ஒரே சின்ன காப்பிலேயோ பாக்கியானி. Okay, கபிலோ சொல்லிருப்பேன். காப்பிலேயோ சாரி காப்பிலேயோ பாக்கியானே பஞ்சவிம்சோऽध्याय. Right, we'll go to 26 Shadvimshodhyayah. So like I just put a message in the group, this from 26 and 27 it talks a lot about this Prakriti and Purusha and the interaction between that material energy, how the soul has to keep itself independent of the material body. Very complicated topics, and I was just thinking how best to present it, right? And I felt like it'll be very hard to just explain it as a flow. I have to probably put something much more visual or something easy to understand, because it's very complicated, right? Because we all kind of understand, because that's a fundamental question, because this is essentially the core knowledge, right, that you need to get off. Because like we saw in 25, it says you can just take the Bhakti Margam and not worry about anything. But we are all inquisitive creatures, right? We all question, what do you mean my soul is different from my body? How does my soul not get affected, but my body gets affected? And how am I connected to the supreme consciousness? We have all those questions, and it is important to understand those things as well. It is not a mandatory condition to understand, but it's good to understand, because understanding that can also lead you to liberation. And both of this, you cannot say one is better. Both of this have to coexist, because we're going to live for several years and we're going to always have these questions, right? So I'll come up with a better way of articulating it in the next class. That is, the whole 26 is a huge chapter, some 56, 57 or 60, 70 stanzas or something, I think. Anyway, so that, and then 27 also is related to that. So if you don't follow that thing together, you'll get lost into when you join it in between, right? So anyway, net, I'll explain the meaning of this in a simpler way in the next class. So we'll kind of go through the chapter today. Let me see.
So Jayashree Shankar, you can be student, and Narayani, you can be student. First off, Shri Bhagavanuvacha अथ ते संप्रवक्ष्यामि, तत्त्वानां लक्षणं पृथक् यद्विधित्वा विमुच्येत, पुरुषः प्राकृतैर्गुणैः. श्रीभगवानुवाच अथ ते संप्रवक्ष्यामि तत्त्वानां लक्षणं पृथक् यद्विदित्वा विमुच्येत पुरुषः प्राकृतैर्गुणैः. श्रीभगवानुवाच अथ ते सम्प्रवक्ष्यामि तत्त्वानां लक्षणं पृथक् यद्विदित्वा विमुच्येत पुरुषः प्राकृतैर्गुणैः. Paisa one time then. One time done. Okay. Shri Bhagavanuvach atate sampravakshami tattvanam lakshanam pratak yat viditva vimuchyeta purushah prakritair gunaihi. ज्ञानं निःश्रेयसार्थाय, पुरुषस्यात्म दर्शनं यदाहुर्वर्णये तत्ते, हृदय ग्रंथि भेदनम्. ज्ञानं निःश्रेयसार्थाय पुरुषस्यात्मदर्शनं यदाहुर्वर्णये तत्ते हृदय ग्रंथि भेदनम्. ज्ञानं निःश्रेयसार्थाय पुरुषस्यात्मदर्शनं यदाहुर्वर्णये तत्ते हृदयग्रन्थिभेदनम्. ज्ञानं निःश्रेयसार्थाय पुरुषस्यात्मदर्शनं यदाहुर्वर्णये तत्ते हृदयग्रन्थिभेदनम्. अनादिरात्मा पुरुषो, निर्गुणः प्रकृतेः परः, प्रत्यग्धामा स्वयं ज्योतिः, विसर्गान् ज्योतिः. Next line the ir goes away. Vishwam yena samanvitam. Anadiratma purusho nirgunah prakriteः parah, pratyagdhama swayam jyotihi, vishwam yena samanvitam. अनादिरात्मा पुरुषो निर्गुणः प्रकृतेः परः प्रत्यग्धामा स्वयं ज्योतिः विश्वं येन समन्वितम्. अनादिरात्मा पुरुषो निर्गुणः प्रकृतेः परः प्रत्यग्धामा स्वयं ज्योतिः विश्वं येन समन्वितम्. स एष प्रकृतिं सूक्ष्मां, दैवीं गुणमयीं विभुः यदृच्छयैवोपगतां, one word, यदृच्छयैवोपगतां, breaking that ma, im, next word starts with a अभ्यपद्यत लीलया. स एष प्रकृतिं सूक्ष्मां दैवीं गुणमयीं विभुः यदृच्छयैवोपगताम् अभ्यपद्यत लीलया. स एष प्रकृतिं सूक्ष्मां दैवीं गुणमयीं विभुः यदिच्छयैवोपगताम् अभ्यपद्यत लीलया. स एष प्रकृतिं सूक्ष्मां दैवीं गुणमयीं विभुः यदृच्छयैवोपगताम् अभ्यपद्यत लीलया. गुणैर्विचित्राः सरूपाः प्रकृतिं प्रजाः विलोक्य मुमुहे सद्यः, स इह ज्ञानगूहया. गुणैर्विचित्राः सृजतीं सरूपाः प्रकृतिं प्रजाः विलोक्य मुमुहे सद्यः, स इह ज्ञानगूहया. गुणैर्विचित्राः सृजतीं सरूपाः प्रकृतिं प्रजाः विलोक्य मुमुहे सद्यः स इह ज्ञानगूहया. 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 गुणैर्विचित्राः सृजतीं सरूपाः प्रकृतिं प्रजाः विलोक्य मुमुहे सद्यः स इह ज्ञानगूहया. एवं
Rajesh, sorry. The Gunair Vichitraha, Visarga Karala, or is it Now Vichitra? Vichitranga is, it becomes is. Vichitras. Vichitras. Okay, got it. Thank you. Evam parabhidhyanena, कर्तृत्वं प्रकृतेः पुमान् कर्मसु क्रियमाणेषु गुणैरात्मनि मन्यते. एवं पराभिध्यानेन कर्तृत्वं प्रकृतेः पुमान् कर्मसु क्रियमाणेषु गुणैरात्मनि मन्यते. एवं पराभिध्यानेन कर्तृत्वं प्रकृतेः पुमान् कर्मसु क्रियमाणेषु गुणैरात्मनि मन्यते. एवं पराविद्यानेन कर्तृत्वं प्रकृतेः पुमान् कर्मसु क्रियमाणेषु गुणैरात्मनि मन्यते. तदस्य संसृतिर्बन्धः पारतन्त्र्यं च तत्कृतं भवत्य कर्तुरीशस्य, either you can say it together, or कर्तुरीशस्य or भवत्य कर्तुरीशस्य साक्षिणो निवृतात्मनः. तदस्य संसृतिर्बन्धः पारतन्त्र्यं च तत्कृतं भवत्य कर्तुरीशस्य साक्षिणो निवृतात्मनः. तदस्य संसृतिर्बन्धः पारतन्त्र्यं च तत्कृतं भवत्यकर्तुरीशस्य साक्षिणो निर्वृतात्मनः. तदस्य संसृतिर्बन्धः पारतन्त्र्यं च तत्कृतं भवत्यकर्तुरीशस्य साक्षिणो निवृतात्मनः. कार्य कारण कर्तृत्वे कारणं प्रकृतिं विदुः भोक्तृत्वे सुख दुःखानां पुरुषं प्रकृतेः परम्. कार्यकारणकर्तृत्वे कारणं प्रकृतिं विदुः भोक्तृत्वे सुख दुःखानां पुरुषं प्रकृतेः परम्. कार्यकारणकर्तृत्वे कारणं प्रकृतिं विदुः भोक्तृत्वे सुखदुःखानां पुरुषं प्रकृतेः परम्. कार्यकारणकर्तृत्वे कारणं प्रकृतिं विदुः भोक्तृत्वे सुखदुःखानां पुरुषं प्रकृतेः परम्. देवहूतिरुवाच प्रकृतेः पुरुषस्यापि लक्षणं पुरुषोत्तमं ब्रूहि कारणयोरस्य सदसच्च यदात्मकं. सत् असत्, so that joined there, सदसच्च यदात्मकं. देवहूतिरुवाच प्रकृतेः पुरुषस्यापि लक्षणं पुरुषोत्तमं ब्रूहि कारणयोरस्य सदसच्च यदात्मकम्. देवहूतिरु Sorry, दे Rajesh, the first line, Purushottamam or just Purushottama? पुरुषोत्तमम्. Okay, thank you, Rajesh. देवहूतिरुवाच प्रकृतेः पुरुषस्यापि लक्षणं पुरुषोत्तमं ब्रूहि कारणयोरस्य सदसच्च यदात्मकम्. देवहूतिरुवाच प्रकृतेः पुरुषस्यापि लक्षणं पुरुषोत्तमं ब्रूहि कारणयोरस्य सदसच्च यदात्मकम्. श्री भगवानुवाच यत्तत् त्रिगुणम् अव्यक्तं नित्यं सदसत् आत्मकम्. If you want to break it, सदसदात्मकं प्रधानं प्रकृतिं प्राहुः, just breaking that ra visarga on the comma, प्राहुः अविशेषं विशेषवत्. श्री भगवानुवाच यत्तत् त्रिगुणमव्यक्तं नित्यं सदसदात्मकं प्रधानं प्रकृतिं प्राहुः अविशेषं विशेषवत्. श्रीभगवानुवाच यत्तत् त्रिगुणमव्यक्तं नित्यं सदसदात्मकं प्रधानं प्रकृतिं प्राहुः अविशेषं विशेषवत्.
श्रीभगवानुवाच यत्तत्त्रिगुणम् अव्यक्तं नित्यं सदसदात्मकं प्रधानं प्रकृतिं प्राहुः अविशेषं विशेषवत् पंचभिः ब्रह्म चतुर्भिर्दशभिस्तथा एतच् चतुर्विंशतिकं गणं प्राधानिकं विदुः पंचभिर्ब्रह्म चतुर्भिर्दशभिस्तथा एतच् चतुर्विंशतिकं गणं प्राधानिकं विदुः पंचभिर्ब्रह्म चतुर्भिर्दशभिस्तथा एतच्चतुर्विंशतिकं गणं प्राधानिकं विदुः पंचभिर्ब्रह्म चतुर्भिर्दशभिस्तथा एतच्चतुर्विंशतिकं गणं प्राधानिकं विदुः महाभूतानि पंचैव भूरापोऽग्निर् so भूरापोऽग्निर्मरुन्नभः तन्मात्राणि च तावन्ति गन्धादीनि मतानि मे महाभूतानि पंचैव भूरापोऽग्निर्मरुन्नभः तन्मात्राणि च तावन्ति गन्धादीनि मतानि मे महाभूतानि पंचैव भूरापोऽग्निर्मरुन्नभः तन्मात्राणि च तावन्ति गन्धादीनि मतानि मे महाभूतानि पंचैव भूरापोऽग्निर्मरुन्नभः तन्मात्राणि च तावन्ति गन्धादीनि मतानि मे इन्द्रियाणि दश श्रोत्रं त्वग् दृग्रसन it's like two words of drik which is like eyes rasana which is the sense of taste so dृग्रसन नासिकाः बाक्करौ चरणौ मेढ्रं पायुर्दशम उच्यते इन्द्रियाणि दश श्रोत्रं त्वग्दृग्रसननासिकाः वाक्करौ चरणौ मेढ्रं पायुर्दशम उच्यते इन्द्रियाणि दश श्रोत्रं त्वग्दृग्रसननासिकाः वाक्करौ चरणौ मेढ्रं पायुर्दशम उच्यते इन्द्रियाणि दश श्रोत्रं त्वग्दृग्रसननासिकाः वाक्करौ चरणौ मेढ्रं पायुर्दशम उच्यते मनो बुद्धिर ahankarah I'm just breaking so you can understand that buddhir ahankarah visarga comma ish goes away next word chittam ityantaratmakam breaking at the chittam ityantaratmakam chaturdha lakshyate bhedo comma vritya lakshana rupaya mano buddhirahankarah चित्तम इत्यंतरात्मकं चतुर्धा लक्ष्यते भेदो वृत्त्या लक्षण रूपया मनो बुद्धिरहंकारः चित्तम इत्यंतरात्मकं चतुर्धा लक्ष्यते भेदो वृत्त्या लक्षण रूपया मनो बुद्धिरहंकारः चित्तम इत्यंतरात्मकं चतुर्धा लक्ष्यते भेदो वृत्त्या लक्षणरूपया एतावानेव संख्यातो ब्रह्मणः सगुणस्य सन्निवेशो मया प्रोक्तो यः कालः पञ्चविंशकः एतावानेव संख्यातो ब्रह्मणः सगुणस्य सन्निवेशो मया प्रोक्तो यः कालः पञ्चविंशकः एतावानेव संख्यातो ब्रह्मणः सगुणस्य सन्निवेशो मया प्रोक्तो यः कालः पञ्चविंशकः
एतावानेव सङ्ख्यातो ब्रह्मणः सगुणस्यः सन्निवेशो मया प्राप्तो यः कालः पञ्चविंशकः। Second line, Maya Prokto. ओ मया प्रोक्तो Prabhavam Paurusham Prahuhu, Kalameke Yato Bhayam Ahankar Avimudasya, if you want to break it, that ra, Kartuf Prakriti Miyushaha. Prabhavam Paurusham Prahuhu Kalameke Yato Bhayam Ahankara Vimudasya Kartuf Prakriti Miyushaha. प्रभावं पौरुषं प्राहुः कालमेके यतो भयम् अहङ्कारविमूढस्य कर्तुः प्रकृतिमीयुषः प्रभावं पौरुषं प्राहुः कालमेके यतो भयम् अहङ्कारविमूढस्य कर्तुः प्रकृतिमीयुषः। Okay, we'll switch to the next round. Sindhuji, you can be student, and Sriram, you can be student. Prakrite guna samyasya, nirvisheshasya manavi, short e, cheshta yatas sa bhagavan, kala ityupalakshitah. Prakrite guna samyasya nirvisheshasya manavi, cheshta yatas sa bhagavan, kala ityupalakshitah. प्रकृतेर्गुणसाम्यस्य निर्विशेषस्य मानवी चेष्टा यदस भगवान् काल इत्युपलक्षितः। प्रकृतेर्गुणसाम्यस्य निर्विशेषस्य मानवी चेष्टा यदस भगवान् काल इत्युपलक्षितः। Antah purusha rupena, kala rupena yo bahihi samanvetyesha sattvanam, bhagavan atma mayaya. Antah purusha rupena kala rupena yo bahihi samanvetyesha sattvanam, bhagavan atma mayaya. अन्धपुरुषरूपेण कालरूपेण यो बहिः समन्वेत्येष सत्त्वानां भगवानात्ममायया। अन्तःपुरुषरूपेण कालरूपेण यो बहिः समन्वेत्येष सत्त्वानां भगवान् आत्ममायया। दैवात् क्षुभित धर्मिण्यां, स्वस्यां योनौ परः पुमान् आधत्त वीर्यं सासूत, महत् तत्त्वं हिरण्मयम्. दैवात् क्षुभित धर्मिण्यां स्वस्यां योनौ परः पुमान् आधत्त वीर्यं सासूत, महत् तत्त्वं हिरण्मयम्. दैवात् क्षुभितधर्मिण्यां स्वस्यां योनौ परः पुमान् आधत्त वीर्यं सासूद महत्तत्त्वं हिरण्मयम्। दैवाक्षभिदधर्मिण्यां स्वस्यां योनः परः पुमान् आदत्त वीर्यं सासूत महत्तत्त्वं हिरण्मयम्। विश्वम् आत्मगतं व्यञ्जन्, कूटस्थो जगदङ्कुरः, जगद अंकुरः, you can say it together, जगदङ्कुरः, स्वतेजसा पिबत् तीव्रं, breaking that ma, im, next verse starts with the a, आत्म प्रस्वापनं तमः. विश्वमात्मगतं व्यञ्जन् कूटस्थो जगदङ्कुरः, स्वतेजसा पिबत् तीव्रम् आत्मप्रस्वापनं तमः. विश्वमात्मगतं व्यञ्जन् कूटस्थो जगदङ्कुरः स्वतेजसा पिबत् तीव्रम् आत्मप्रस्वापनं तमः। विश्वमात्मगतं व्यञ्जन् कूटस्थो जगदङ्कुरः
स्वतेजसा पिबतीव्रम्. स्वे तेजसा बिबति भ्राम् आत्मप्रस्वाबनं तमः. On the second line, just the first word, it's using swe. It is swatejasa. Oh, स्वतेजसा. Okay. Yattat sattva gunam swachham, shantam bhagavatah padam yadahur vasudevakyam, chittam tan mahadatmakam. Yattat sattva gunam swachham shantam bhagavatah padam yadahur vasudevakyam chittam tan mahadatmakam. यत्तत् सत्त्वगुणं स्वच्छं शान्तं भगवदपदं यदाहुर्वासुदेवाख्यं चित्तं तन्महदात्मकम्. यत्तत् सत्त्वगुणं स्वच्छं शान्तं भगवतः पदं यदाहुर्वासुदेवाख्यं चित्तं तन्महदात्मकम्. Swachhatvam avikaritvam, breaking it at mother, shantatvam iti chetasah vrittibhir lakshanam proktam, yathapam prakrutif para. Swachhatvam avikaritvam shantatvam iti chetasah vrittibhir lakshanam proktam yathapam prakrutif para. स्वच्छत्तमविकारित्वं शान्तत्वमिति चेतसः वृत्तिभिर्लक्षणं प्रोक्तं यथापां प्रकृतिः परा. स्वच्छत्वम् अविकारित्वं शान्तत्वम् इति चेतसः वृद्धिभिर्लक्षणं प्रोक्तं यथापां प्रकृतिः परा. Mahat tatvat bikurvanath. The and the bha there, we're going to put a comma, vanat, comma, it. Bhagavat virya sambhavat kriya shaktir ahankaraha, breaking at the dra, then ahankaraha, visargan, comma, the is goes away. Tribidas samapadyata. Mahat tatvad bikurvanat bhagavat virya sambhavat kriya shaktir ahankarah trividhas samapadyata. महत्तत्वाद् विगुर्वाणाद् भगवद्वीर्यसम्भवाद् क्रियाशक्तिरहङ्कारः त्रिविधः समपद्यता. महत्तत्वात् विकुर्वाणात् भगवत् वीर्यसम्भवात् क्रियाशक्तिरहङ्कारः त्रिविधः समपद्यता. Anuj, you had a question or something? No, I was thinking Padyataha. When she said, I thought she was saying using Visarga. Oh, okay. Yeah, Padyata. Padyata. Vaikarikas taijasascha, tamasascha yato bhavah manasas chendriyanam cha, bhutanam mahatamapi. Vaikarikas taijasascha tamasascha yato bhavah manasaschendriyanam cha bhutanam mahatamapi. वैकारिकस्तैजसश्च तामसश्च यदो भवः मनसश्चेन्द्रियाणां च भूतानां महतामपि. वैकारिकस्तैजसश्च तामसश्च यदो भवः मनोश्चेन्द्रियाणां च भूतानां महतामपि. Second line, first word, manasash. Oh, manasascendriyanam cha bhutanam mahataamapi. Rajesh, what's the meaning of sascha? I mean, it's coming 3 times in the... Yeah, because tamasaha cha. Oh, So, அப்படியா? Okay. tamas and. Oh, So okay. because the tamasaha is coming, that it takes It joins it. Okay, got joins it. ish, yeah. Thanks. Sahasra shirasam sakshat. So the dhya that is there, just breaking it, it and the ya, sakshat, comma, yamanantam prachakshate, sankarshanakyam purusham, comma, bhutendriya manomayam.
सहस्रशिरसं साक्षात् यमनन्तं प्रचक्षते संकर्षणाख्यं पुरुषं भूतेन्द्रियमनोमयम् सहस्रशिरसं साक्षाद् यमनन्दं प्रजक्षदे सङ्घर्षणाख्यं पुरुषं भूतेन्द्रियमनोमयम् सहस्रशिरसं साक्षात् यमनन्दं प्रसक्षते संकर्षणाख्यं पुरुषं भूतेन्द्रियमनोमयम् कर्तृत्वं करणत्वं च कार्यत्वं चेति लक्षणं शांत घोर विमूढत्वं breaking at that me iti va syadahankritehe. If you want to break it, you can break it at da syadahankritehe. Kartritvam karanatvam cha karyatvam cheti lakshanam shanta ghora vimudhatvam iti va syadahankritehe. कर्तृत्वं करणत्वं च कार्यत्वं चेति लक्षणं शान्तघोरविमूढत्वम् इति वा स्यादहङ्कृतेः कर्तृत्वं करणत्वं च कार्यत्वं चेति लक्षणं शान्तघोरविमूढत्वम् इति वा स्यात् हङ्कृतेः Vaikarikat vikurvanat, the in that is there, that becomes it, vikurvanat, manas tattvam ajayata yat sankalpa vikalpabhyam, vartate kama sambhavah. Vaikarikat vikurvanat manas tattvam ajayata yat sankalpa vikalpabhyam vartate kama sambhavah. वैकारिकाद्विगुर्वाणाद् मनस्तत्त्वमजायत यत्सङ्कल्पविकल्पाभ्यां वर्तते कामसम्भवः वैकारिकात् विगुर्वाणात् नमस्तस्त्वमजायत यत् संकल्पविकल्पाभ्यं वर्तते कामसम्भवः. The first line after the comma, manas tattvam. वैकारिकात् विगुर्वाणात् मनस्तत्त्वमजायत यत् संकल्पविकल्पाभ्यं वर्तते कामसम्भवः. अल्पाभ्याम Tabhyam. Okay. Yad vidur hya niruddhakyam. So you cannot quite break it. So yad vidur hya niruddhakyam, Hrishikaanam adishwaram, breaking at that ma. Sharadendivara shyamam, samradhyam yogibish shanaihi. Yad vidurhya niruddhakyam Hrishikaanam adhishwaram Sharadendivara shyamam samradhyam yogibhish shanaihi. यद्विदुर्ह्यनिरुद्धाख्यं हृषीकाणामधीश्वरं शारदेन्दीवरश्यामं सम्राध्यं योगिभिः शनैः यत् विदुर्ह्यनिरुद्धाख्यं कृषिकाणाम् अधीश्वरं शारदेन्दीवरश्यामं सम्राज्ञं योगिभिः शनैः. तैजसात्तु विकुर्वाणात्, बुद्धि तत्त्वम् अभूत्सति द्रव्य स्फुरण विज्ञानं, ब्रेकिंग एट दैट मा, इंद्रियाणाम् अनुग्रहः. तैजसात्तु विकुर्वाणात् बुद्धि तत्त्वम् अभूत्सति द्रव्य स्फुरण विज्ञानम् इंद्रियाणाम् अनुग्रहः. तैजसात्तु विगुर्वाणाद् बुद्धितत्त्वमभूत्सति द्रव्यस्फुरणविज्ञानम् इन्द्रियाणामनुग्रहः. तैजसात्तु विकुर्वाणात् बुद्धितत्त्वम् अभूत्सति द्रव्यस्फुरणविज्ञानम् इन्द्रियाणाम् अनुग्रहः. Second line, द्रव्य स्फुरण विज्ञानम्. द्रव्यस्फुरणविज्ञानम् इन्द्रियाणाम् अनुग्रहः.
संशयोत विपर्यासो, निश्चय स्मृतिरेव च स्वाप इत्युच्यते बुद्धेः विसर्ग कॉमा नेक्स्ट वर्ड इर goes away लक्षणं वृत्तितः पृथक् संशयोत विपर्यासो निश्चय स्मृतिरेव च स्वाप इत्युच्यते बुद्धेः लक्षणं वृत्तितः पृथक् संशयोध विपर्यासो निश्चय स्मृतिरेव च स्वाव इत्युच्यते बुद्धेः लक्षणं वृत्तितः पृथक् संशयोदविपर्यासो निश्चयः संवृत्तिरेव च स्वाप इत्युच्यते बुद्धेः लक्षणं वृत्तितः पृथक् सेकंड इत्युच्यते स्वाप इत्युच्यते बुद्धेः लक्षणं वृत्तितः पृथक् तैजसानीन्द्रियान् एव इट्स तैजसान् इन्द्रियान् तैजसानि इन्द्रियाणि but becomes long neither so तैजसानीन्द्रियान् एव comma क्रिया ज्ञान विभागशः प्राणस्य हि क्रिया शक्तिः विसर्ग comma next word it goes away बुद्धेर विज्ञान शक्तिता तैजसानीन्द्रियान् एव क्रिया ज्ञान विभागशः प्राणस्य हि क्रिया शक्तिः बुद्धेर विज्ञान शक्तिता तैजसानीन्द्रियाण्येव क्रिया ज्ञान विभागशः प्राणस्य हि क्रियाशक्तिः बुद्धेर्विज्ञानशक्तिदा शक्तिता sorry last word शक्तिदा तैजसानिन्द्रियाण्येव क्रियाज्ञान विभाषः विभागशः वा यशः विभागशः प्राणस्य हि क्रियाशक्तिः बुद्धिर्विज्ञानशक्तिता and the first line la तैजसानीन्द् a long e in the naak so it's तैजसानीन्द्रियान् एव तैजसानीन्द्रियाण्येव yeah I'll do one more तामसाच्च विकुर्वाणात् again the becomes it and comma भगवत वीर्य चोदितात् शब्द मात्रम अभूत तस्मात् again there are two nas there one of them becomes an it तस्मात् comma नभस् श्रोत्रम तु शब्दगम तामसाच्च विकुर्वाणात् भगवत वीर्य चोदितात् शब्दमात्रम अभूत तस्मात् नभस् श्रोत्रम तु शब्दगम तामसाच्च विकुर्वाणाद् भगवद्वीर्यचोदिताद् शब्दमात्रमभूत् तस्माद् नभःश्रोत्रं तु शब्दगम् तामसाश्च विकुर्वाणात् भगवद्वीर्यचोदितात् सप्तमात्रम् अभूत् तस्मात् नभःश्रोत्रं तु शब्दगम् शब्दमात्रम अभूत तस्मात् सप्तमात्रम् अभूत् तस्मात् नभःश्रोत्रं तु शब्दगम्. Right, we'll switch one last group. Vanigar, you can be a student. And Vijay, can you be a student today? I was not sure if you were available. பண்ண முடியும் Okay. Yeah. अर्थाश्रयत्वं शब्दस्य द्रष्टुर्लिङ्गत्वमेव च तन्मात्रत्वं च नभसो लक्षणं कवयो विदुः अर्थाश्रयत्वं शब्दस्य द्रष्टुर्लिङ्गत्वमेव च तन्मात्रत्वं च नभसो लक्षणं कवयो विदुः अर्थाश्रयत्वं शब्दस्य द्रष्टुर्लिङ्गत्वमेव च तन्मात्रत्वं च नभसो लक्षणं कवयो. So Vanigar, you got muted. अर्थाश्रय
I read it completely. Do Okay, you all want right. me I to know read your it again? voice was breaking up, but अर्थाश्रयत्वं शब्दस्य okay. अर्थाश्रयत्वं शब्दस्य दृष्टुलिङ्गत्वमेव च तन्मात्रत्वं च नपेषु लक्षणं कवयो विदुः second line, nabhaso. नभसो लक्षणं कवयो विदुः Bhutanam chidra datritvam, comma, bahir antaramevacha. Easy to say that way. Bahir antaramevacha. Pranendriyatma dishnyatvam, comma, nabhaso vritti lakshanam. Bhutanam chidradhatritvam bahir antaramev cha pranendriyatmadishnyattvam nabaso vritti lakshanam. भूतानां छिद्रदातृत्वं बहिरन्तरमेव च प्राणेन्द्रियात्मधिष्ण्यत्वं नभसो वृत्तिलक्षणम् भूतानां चित्रधातृत्वं बहिरन्तरमेव च प्राणेन्द्रियात्मदिष्ण्यत्वं नपसो वृत्तिलक्षणम् Nabasash shabda tanmatrat, comma, kala gatya vikurvatah sparsho bhavat, sparsho abhavat, but a symbol is there. Sparsho bhavat tato vayuhu, visarga, comma, is goes away. Tvak sparshasya cha sangrahah. Nabasash shabda tanmatrat kala gatya vikurvatah sparsho bhavat tato vayuhu tvak sparshasya cha sangrahah. नभषः शब्दतन्मात्रात् कालगत्या विकुर्वतः स्पर्शो भवत्ततो वायुः त्वक्स्पर्शस्य च संग्रहः नभषः शब्दतन्मात्रात् कालगत्या विकुर्वतः स्पर्शो भवत्तदो वायुः त्वक्स्पर्शस्य च संग्रहः Sparshasya. स्पर्शस्य Yeah. Mridutvam katinatvam cha, comma, shaityam ushnatvamev cha etat sparshasya sparshatvam, comma, tanmatratvam nabhasvatah. Mridutvam katinatvam cha shaityam ushnatvamev cha etat sparshasya sparshatvam tanmatratvam nabhasvatah. मृदुत्वं कठिनत्वं च स्पर्शस्य स्पर्शत्वं तन्मात्रत्वं नभस्वतः No, sorry, Vanikar, can you say it again? Somehow I didn't hear. Somehow it's felt like you skipped a thing. Yeah. Okay. मृदुत्वं कठिनत्वं च शैत्यमुष्णत्वमेव च एतत् स्पर्शस्य सः Actually, உங்களுக்கு break ஆகுது. Break, I don't know. Vanikar, yeah. ஆமா, நீங்க let you me may have to reconnect. you may have to connect to a Yeah. different place or something. Yeah. Vijay, continue, yeah. One second. मृदुत्वं कठिनत्वं च शैत्यम् उष्णत्वम् एव च एतत् स्पर्शत्वं तन्मात्रत्वं नभस्वतः Chalanam, vyuhanam, praptihi, visarga, comma. Next line, the ear goes away. Netritvam, dravya, shabdayoho, sarvendriyanam, atmatvam, comma, vayo, karmabhi, lakshanam. Chalanam, vyuhanam, praptihi, netritvam, dravya, shabdayoho,
सर्वेन्द्रियाणाम् आत्मत्वं वायोः कर्माभिलक्षणम्. நான் சொல்றேன், அவ அப்புறம் கனெக்ட் பண்ணட்டும். I think she's on, yeah. Oh, she's on. Okay, okay. Yeah. Okay. चालनं व्यूहनं प्राप्तेः नेतृत्वं द्रव्यशब्दयोः सर्वेन्द्रियाणाम् आत्मत्वं वायोः कर्मभिलक्षणम्. First line, praptihi. You said prapte, it's praptihi. Oh yeah. चालनं व्यूहनं प्राप्तिः नेतृत्वं द्रव्यशब्दयोः सर्वेन्द्रियाणाम् आत्मत्वं वायोः कर्मभिलक्षणम्. वायोः कर्माभिलक्षणम्. चालनं व्यूहनं प्राप्तिः नेतृत्वं द्रव्यशब्दयोः सर्वेन्द्रियाणाम् आत्मत्वं वायोः कर्माभिलक्षणम्. वायोश्च स्पर्श तन्मात्रात् it, comma. Next one starts with a ra. Rupam दैवेरितादभूत samuthitam tatas tejah, that ish goes away, visarga comma tejah, chakshu rupopalambanam. वायोश्च स्पर्शतन्मात्रात् रूपं दैवेरितादभूत समुत्थितं ततस्तेजः चक्षुरूपोपलम्भनम्. वायोश्च स्पर्श तन्मात्रात् रूपं दैवेरितादभूत समुत्थितं ततस्तेजः चक्षुरूपोपलम्भनम्. वायोश्च स्पर्शतन्मात्रात् रूपं दैवेरितादभूत समुत्थितं ततस्तेजः चक्षुरूपोपलम्भनम्. द्रव्याकृतित्वं गुणता, व्यक्ति संस्थात्वं एव च तेजस्त्वं तेजसस् साध्वी, रूप मात्रस्य वृत्तयः. द्रव्याकृतित्वं गुणता व्यक्ति संस्थात्वमेव च तेजस्त्वं तेजसः साध्वी रूपमात्रस्य वृत्तयः. द्रव्याकृतित्वं गुणता व्यक्ति संस्थात्वमेव च तेजस्त्वं तेजसः साध्वी रूपमात्रस्य वृत्तयः. द्रव्याकृतित्वं गुणता व्यक्ति समस्तात्वमेव च तेजस्त्वं तेजसः सात्वी रूपमात्रस्य वृत्तयः. ह्योतनं पचनं पानं, breaking the ma, अदनं हिममर्दनं तेजसो वृत्तयस्त्वेताः, शोषणं क्षुत्रिडेव च. द्योतनं पचनं पानं अदनं हिममर्दनं तेजसो वृत्तयस्त्वेताः शोषणं क्षुत्रिडेव च. द्योतनं पचनं पानम् अदनं हिममर्दनं तेजसो वृत्तयस्त्वेताः शोषणं क्षुत्रिडेव च. द्योधनं पचनं पानम् अधनं हिमम् अर्धनं तेजसो हृदयस्वेदाः शोषणं क्षुत्रिडेव च. And the first line, last word, I don't think you can break it as himam ardhanam, at least hima mardanam only. இது அப்படி பிரிச்சிருக்குதுல, ஹிம மர்தனம். ஓகே, ஹிம மர்தனம், yeah. Okay. ரூப மாத்ராத் விகுர்வாணாத் it, तेजसो दैव चोदितात् रस मात्रम, I'm just breaking at the matram, abhut tasmat
the I'm breaking it. It, comma. Next word starts with the A. Ambo jihva rasagraha. Rupamatraad vikurvanat tejaso daiva choditat rasamatram abhut tasmat ambo jihva rasagraha. रूपमात्राद् विकुर्वाणात् तेजसो दैवचोदितात् रसमात्रम् अभूत् तस्मात् अम्भो जिह्वा रसग्रहः रूपमात्रात् विकुर्वाणात् तेजसोधैव चोदितात् रसमात्रम् अभूत् तस्मात् अम्बोज जिह्वारसग्रहः Kashayo maduras tiktaha, comma. Katvamla iti naikadha bhautikānām vikārēna, comma, rasa eko vibidhyate. Kashayo madurastiktaha katvamla iti naikadha bhautikānām vikārēna rasa eko vibidhyate. Oh, Shivani, go mute. कला You go ahead. कषायो मधुरस्तिक्तः कट्वम्ल इति नैकता भौतिकानां विकारेण एकधा रसएको विभित्यते. You can go now. Okay, Yeah, sorry. question. Yeah. कषायो मधुरसिक्तः कट्वम्ल इति नैकधा भौतिकानां विकारेण रस एको विभिद्यते. Kledanam pindanam triptihi, comma. Prananapyayenondanam. Cannot break that word. So prananapyayenondanam, comma. Tapapanodho bhuyastvam, breaking at that ma, comma. Ambaso vrittayas tvimaha. Kledanam pindanam triptihi prananapyayenondanam तापापनोदो भूयस्त्वम् अम्भसो वृत्तयस्त्विमाः. क्लेदनं पीडनं तृप्तिः प्राणनाप्यायनो नोन्दनं तापापनोदो भूयस्त्वम् अम्भसो वृत्तयस्त्विमाः. First line, second word, pindanam. क्लेदनं पिण्डनं तृप्तिः. क्लेधनं पिन्धनं तृप्तिः प्राणनाप्याय नोन्धनं तापापनोतो भूयस्त्वम् अम्भसो वृत्तयस्त्विमाः. Rasa matrat vikurvanat, comma, breaking the da, it ambaso daiva choditat gandha matram, I'm breaking at that ma again, matram abhut tasmat, comma, prithvi ghanastu gandhagaha. Rasamatrat vikurvanat ambhaso daiva choditat gandhamatram abhut tasmat prithvi ghanastu gandhagaha. रसमात्राद् विकुर्वाणात् अम्भसो दैवचोदितात् गन्धमात्रम् अभूत् तस्मात् पृथ्वी घ्राणस्तु गन्धगः. रसमात्रात् विकुर्वाणात् अम्भसो दैव चोदितात् गन्धमात्रम् अभूत् तस्मात् पृथ्वी क्राणस्तु गन्धगः. Karamba puti saurabhya, then that line is going to be together. Shantogram ladibi, it's one word. Shantogram ladibif, long word. Pritake, cannot break that word. Dravya vayava vaishamyat, comma. Gandha
एको विभिद्यते करम्भपूति सौरभ्य शान्तो ग्राम्लादिभिः पृथक् द्रव्यावयव वैषम्यात् गन्ध एको विभिद्यते करम्भपूतिसौरभ्यशान्तो ग्राम्लादिभिः पृथक् वैषम्यात् गन्ध एको विभिद्यते करम्भभूति सौरभ्यशान्तो ग्रामलादिभिः पृथक् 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 द्रव्यावयव वैषम्यात् गन्धये को विभिद्यते भावनं ब्रह्मणस्थानं धारणं सद्विशेषणं सर्वसत्त्वगुणोद्भेदः पृथिवीवृत्तिलक्षणम् भावनं ब्रह्मणस्थानं धारणं सद्विशेषणं सर्वसत्त्वगुणोद्भेदः पृथिवीवृत्तिलक्षणम् भावनं ब्रह्मणस्थानं धारणं सद्विशेषणं सर्वसत्त्वगुणोद्भेदः पृथिवीवृत्तिलक्षणम् भावनं ब्रह्मणस्थानं धारणं सद्विशेषणं सर्वसत्त्वगुणोद्भेदः पृथ्वीवृत्तिलक्षणम् And the word Prithvi. Okay. Prithilakshanam. We'll do two more. Nabho guna visheshorto, yasya thach chotram uchyate, vayor guna visheshorto, yasya tat sparshanam viduhu. Nabho guna visheshorto, yasya tat chotram uchyate, vayor guna visheshorto, yasya tat sparshanam viduhu. नभो गुणविशेषोऽर्थो यस्य तच्छ्रोत्रमुच्यते वायोर्गुणविशेषोऽर्थो यस्य तत्स्पर्शनं विदुः नभो गुणविशेषोऽर्थो यस्य तच्छ्रोत्रमुच्यते वायोर्गुणविशेषोऽर्थो यस्य तत्स्पर्शनं विदुः तेजो गुण विशेषोर्तो यस्य तच् चक्षुरुच्यते अंभो गुण विशेषोर्तो यस्य तत् रसनं विदुः भूमेर् गुण विशेषोर्तो यस्य स घ्राण उच्यते तेजो गुण विशेषोर्तो यस्य तत् चक्षुरुच्यते अंभो गुण विशेषोर्तो यस्य तद्रसनं विदुः भूमेर्गुण विशेषोर्तो यस्य स घ्राण उच्यते तेजो गुणविशेषोऽर्थो यस्य तच्चक्षुरुच्यते अम्भो गुणविशेषोऽर्थो यस्य तद्रसनं विदुः भूमेर्गुणविशेषोऽर्थो यस्य स घ्राण उच्यते तेजो गुणविशेषोऽर्थो यस्य तच्चक्षुरुच्यते अम्भो गुणविशेषोऽर्थो यस्य तत्रसनं विदुः विशेषोऽर्थो यस्य स घ्राण उच्यते. We'll stop here for today. We'll do the Dashamaskandam third chapter. If you want to open your second book, right? அது எத்தனாவது 10வது சாப்டர் 10th canto 3rd chapter. ஒரு செகண்ட் ராஜேஷ்.
What is the significance of this particular இதான் கிருஷ்ணாவதாரம். Oh, but 10th canto the main Krishnavadaram. Why third chapter? Third So chapter. that's where the birth is taking place. Birth is taking place. Okay. Yeah. So nama Narayaniyam Dashakam 38, right? That is in 10.3 is Dashakam 38 of Narayaniyam. Okay. I'll start now. Okay. It will take about 10-12 minutes. So I'll chant, you guys can follow it. I'll do it slowly. इति श्रीमद्भागवते दशमस्कन्धे अथ तृतीयोऽध्यायः श्रीशुक उवाच अथ सर्वगुणोपेतः कालः परमशोभनः यर्हे वाजनजन्मर्क्षं शान्तर्क्षग्रहतारकं दिशः प्रसेदुर्गगनं निर्मलोड्गणोदयं महीमङ्गलभूयिष्ठपुरग्रामव्रजाकरा नद्यः प्रसन्नसलिला ह्रदा जलरुहः श्रियः द्विजालिकुलसन्नादस्तबकावनराजयः ववौ वायुः सुखस्पर्शः पुण्यगन्धवः शुचिः अग्न्यश्च द्विजातीनां शान्तास्तत्र समिन्धत मनांस्यासन् प्रसन्नानि साधूनाम् असुरद्रुहां जायमाने जने तस्मिन् नेदुर्दुन्दुभयोधिभिः जगुः किन्नरगन्धर्वाः तुष्टुभुः सिद्धचारणाः विद्याधर्यश्च नृतुः अप्सरोभिः समं तथा मुमुचुर्मुनयो देवाः सुमनांसि मुदान्विताः मन्दं मन्दं जलधराः जगर्जुरनुसागरम् निशीते तम उद्धूते जायमाने जनार्दने देवक्यां देवरूपिण्यां विष्णुः सर्वगुहाशयः आविरासीत् यथा प्राच्यां दिशीन्दुरिव पुष्कलः तमद्भुतं बालकमम्बुजेक्षणं चतुर्भुजं शङ्खगदायुधायुधं श्रीवत्सलक्ष्मं गलशोभिकौस्तुभं पीताम्बरं सान्द्रपयोधसौभगम् महार्हवैदूर्यकिरीटकुण्डलत्विषापरिष्वक्तसहस्रकुन्तलम् उद्दामकाञ्चङ्गदकङ्कणादिभिः विरोचमानं वसुदेव ऐक्षत स विस्मयोत्फुल्लविलोचनो हरिं सुतं विलोक्यानकदुन्दुभिस्तथा कृष्णावतारोत्सवसम्भ्रमोऽस्पृशन् मुदा द्विजेभ्यो युतमाप्लुतो गवाम् अथैनमस्तौ अवधार्य पूरुषं परं नताङ्गः कृतदिः कृताञ्जलिः स्वरोचिषा भारतसूतिकागृहं विरोचयन्तं गतभिः प्रभाववित् वसुदेवोवाच विदितोऽसि भवान् साक्षात् पुरुषः प्रकृतेः परः केवलानुभवानन्दस्वरूपः सर्वबुद्धिदृक् स एव स्वप्रकृत्येदं सृष्ट्वाग्रे त्रिगुणात्मकं तदनु त्वं ह्यप्रविष्टः प्रविष्ट इव भाव्यसे यते मे विकृता भावाः तथा ते विकृतैः सह नानावीर्याः पृथग्भूताः विराजं जनयन्ति हि सन्निपत्य समुत्पाद्य दृश्यन्तेऽनुगता इव प्रागेव विद्यमानत्वात् न तेषामिह सम्भवः एवं भवान् बुद्ध्यनुमेयलक्षणैः ग्राह्यैर्गुणैः सन्नपि तद्गुणाग्रहः अनावृतत्वात् बहिरन्तरं न ते सर्वस्य सर्वात्मन आत्मवस्तुनः य आत्मनो दृश्यगुणेषु सन्निति व्यवस्यते स्वव्यतिरेकतो बुधः विनानुवादं न च तन्मनीषितं सम्यक् यतस्त्यक्तमुपाददत् पुमान् त्वत्तोऽस्य जन्मस्थिति संयमान् विभो वदन्त्यनीहाद् अगुणाद् अविक्रियात् त्वहीश्वरे ब्रह्मणि नो विरुध्यते त्वदाश्रयत्वात् उपचर्यते गुणैः सत्वं त्रिलोकस्थितये स्वमायया बिभर्षि शुक्लं खलु वर्णमात्मनः सर्गाय रक्तं रजसोपबृंहितं कृष्णं च वर्णं तमसा जनात्यये
त्वमस्य लोकस्य विभोरिरक्षिषुः गृहेऽवतीर्णोऽसि ममाखिलेश्वर राजन्यसंज्ञासुरकोटियूतपैः निर्व्यूह्यमाना निहनिष्यसे चमूः अयं त्वसभ्यस्तव जन्मनौ गृहे श्रुत्वा व्रजांस्ते न्यवदीत् सुरेश्वर सतेवतारं पुरुषैः समर्पितं श्रुत्वाधुनैवापि सरत्युधायुधः श्रीशुक उवाच अथैनम् आत्मजं वीक्ष्य महापुरुषलक्षणं देवकी तमुपाधावत् कंसाद्भीता शुचिस्मिता देवक्युवाच रूपं यत्तत् प्राहुरव्यक्तमाद्यं ब्रह्मज्योतिर्निर्गुणं निर्विकारं सत्तामात्रं निर्विशेषं निरीहं सत्वं साक्षात् विष्णुरध्यात्मदीपः नष्टे लोके द्विपरार्धावसाने महाभूतेष्वादिभूतं गतेषु व्यक्ते व्यक्तं कालवेगेन याते भवानेकः शिष्यते शेषसंज्ञः योऽयं कालस्तस्य ते व्यक्तबन्धो चेष्टामाहुश्चेष्टते येन विश्वं निमेषादिर्वत्सरान्तो महीयान् तं त्वेषानं क्षेमधाम प्रपद्ये मर्त्यो मृत्युव्यालभीतः पलायन् लोकान् सर्वान् निर्भयं नाद्य गच्छत त्वत्पादाब्जं प्राप्य यदृच्छयाद्य स्वस्तश्चेते मृत्युरस्मादपैति सत्वं घोरादुग्रसेनात्मजान्नः त्राहि त्रस्तान् भृत्यवित्रासहासि रूपं चेदं पौरुषं ध्यानधिष्ण्यं मा प्रत्यक्षं मां सदृशां कृषिष्ठाः जन्मते मय्यसौ पापो मा विद्यान् मधुसूदन समुद्विजे भवद्हेतोः कंसात् अहमधीरधीः उपसंहर विश्वात्मन् अदो रूपमलौकिकं शङ्खचक्रगदा पद्म श्रियाजुष्टं चतुर्भुजं विश्वं यदेतत् स्वतनौ निशान्ते यथावकाशं पुरुषः परो भवान् बिभर्ति सोऽयं मम गर्भगो भूत् अहो नृलोकस्य विडम्बनं हि तत् श्रीभगवानुवाच त्वमेव पूर्वसर्गे भूः प्रश्निस्वायम्भुवे सति तथायं सुतपा नाम प्रजापतिरकल्मषः युवां वै ब्रह्मणादिष्टौ प्रजासर्गे यदा ततः सन्नियम्येन्द्रियग्रामं ते पाते परमं तपः वर्षवातातपहिम घर्मकालगुणाननु सहमानौ श्वासरोध विनिर्धूतमनुमलौ शीर्णपर्णानिलाहारौ उपशान्तेन चेतसा मत्तः कामान् अभीप्सन्तौ मदराधनमीहतुः एवं वां तप्यतोस्तीव्रं तपः परमदुष्करं दिव्यवर्षसहस्राणि द्वादशेयुर्मधात्मनोः तथा वां परितुष्टोऽहम् अमुना वपुषा नघे तपसा श्रद्धया नित्यं भक्त्या च हृदि भावितः प्रादुरासं वरदराट् युवयोः कामदित्सया ब्रियतां वर इत्युक्ते मादृशो वामृतः सुतः अचूष्टग्राम्यविषयौ अनपत्यौ च दम्पती नवव्रातेपवर्गं मे मोहितौ मम मायया गते मयि युवां लब्ध्वा वरं मत्सदृशं सुतं ग्राम्यान् भोगान् अभुञ्जातां युवां प्राप्तमनोरथौ अदृष्ट्वान्यतमं लोके शीलौदार्यगुणैः समम् अहं सुतो वामभवं वृष्णिगर्भ इति श्रुतः तयोर्वां पुनरेवाहम् आदित्यामास कश्यपात् उपेन्द्र इति विख्यातो वामनत्वाच्च वामनः तृतीयेऽस्मिन् भवेऽहं वै तेनैव वपुषा तवां जातो भूयस्तयोरेव सत्यं मे व्याहृतं सति एतत्त्वां दर्शितं रूपं प्राग्जन्मस्मरणाय मे नान्यता मद्भवं ज्ञानं मर्त्यलिङ्गेन जायते युवां मां पुत्रभावेन ब्रह्मभावेन चासकृत चिन्तयन्तौ कृतस्नेहौ यास्येते मद्गतिं परां श्रीशुक उवाच
इत्युक्त्वा सीधरिस्तूष्णीं भगवान् आत्ममायया पित्रो सम्पश्यतो सद्यो बभूव प्राकृतः शिशुः ततश्च शौरिर्भगवत्प्रचोदितः सुतं समादाय स सूतिकागृहात् यदा बहिर्गन्तुमियेष तर्ह्यजा या योगमाया जनिनन्दजायया तया हृतप्रत्यय सर्ववृत्तिषु द्वास्तेषु पौरेष्वपि शायितेष्वत द्वारस्तु सर्वाः पिहिता दुरत्यया बृहत्कपाटाय सकीलशृङ्खलैः ताः कृष्णवाहे वसुदेव आगते स्वयं व्यवर्यन्त यथा तमोरवेः ववर्षपर्जन्य उपांशुगर्जितः शेषोन्वगाद्वारि निवारयन् फनैः मघो निवर्ष्यत्य सकृत्य मानुजा गम्भीरतो यौ गजवोर्मिफेनिला भयानका वर्तशताकुला नदी मार्गं ददौ सिन्धुरिव श्रियः पतेः नन्दव्रजं शौरिरुपेत्य तत्र तान् गोपान् प्रसुप्तानुपलभ्य निद्रया सुतं यशोदा शयने निधाय तत् सुताम् उपादाय पुनर्गृहानघात् देवक्या शयनेन्यस्य वसुदेवो तदारिकां प्रतिमुच्य पदोर्लोहम् आस्ते पूर्ववधावृतः यशोधानन्दपत्नी च जातं परमबुध्यत न तल्लिङ्गं परिश्रान्ता निद्रयापगतस्मृतिः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे कृष्णजन्मनि तृतीयोऽध्यायः। श्रीहरे नमः श्रीहरे नमः श्रीहरे नमः। गोपिका जीवनस्मरणं गोविन्दा गोविन्द। सद्गुरुनाथ महाराज की जय। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यत् सकलं परस्मै नारायणायेति समर्पयामि। One of the most beautiful chapters of the entire Bhagavatam. This one is, and when we get into the meaning, it will be even more blissful. So the entire 38th chapter condensed, this expansion of that, right? Where Krishna is born, and then Vasudeva is beginning to take Krishna, and then he enters Gokulam, where Nanda Gopa is and Yashoda is. So Beautiful. Thank you, Beautiful. Rajesh. Yeah, thank you for getting us Good to open the second book. That itself feels so good. I Thank you, know. Rajesh. This is going to motivate us to be Wow. on the And track. then trying to keep pace with you in locating. Oh my God, it's unbelievable. Thank you. Yeah, no, it's a good. Thank you, Rajesh. Thank you so much. Happy You have to wait to Janmashtami. get Krishna Avataram, we have to earn the thing to get Krishna Avataram. And you did it. You did it for us today. So thank you. Thank you, all. thank See you, all Rajesh. tomorrow. See you tomorrow. Rajesh. Bye. See you all tomorrow. Thank you. Thank you. Bye, Bye. everyone. Bye.